कर्णप्रियसागरे सलिलावगाहे आकाशवाण्याः सम्प्रसार्यमाणे मध्याह्नकाले संस्कृतसाप्ताहिकी नामाभिधेयके कार्यक्रमे भवतां समेषाम् अभिनन्दनं नमस्करोम्यहम्। कार्यक्रमस्य उद्घोषिका ऋचा झा। श्रोतारः, कस्यचिदपि कार्यक्रमस्यारम्भे मङ्गलवचनानां गीतानां परम्परां वयं पश्यामः। येन हि शुभकार्येण मङ्गलं निश्चप्रचं भवति। तर्हि सुभाषितक्रमे अपि निधिः झा मङ्गलात्मकं वचनं कथयति। आयान्तु, अङ्गीकुर्वन्तु एनं प्रभागम्। दिवसेनैव तत्कुर्यात् येन रात्रौ सुखं वसेत्, यावज्जीवं च तत्कुर्यात् येन प्रेत्य सुखं वसेत्। धन्यवादाः भवत्यै। अर्थात दिन भर ऐसा काम करो जिससे रात में चैन की नींद आ सके। वैसे ही जीवन भर ऐसा काम करो जिससे मृत्यु के पश्चात सुख मिले, अर्थात सद्गति प्राप्त हो। धन्यवाद। कार्यक्रमस्य विषयवस्तुषु साम्प्रतं समयः समागतः प्रसङ्गानुभागस्य। सारल्येन वादयन्त्रैश्च सह गानं करोति अस्माकं सहयोगी नरेन्द्रदत्त सेमवालः। प्रातः स्मरामि ललिता वदनारविन्दम्, बिम्बाधरम् पृथुलमौक्तिकशोभिनासम्, आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम्, मन्दस्मितम् मृगमदोज्ज्वलभालदेशम्, प्रातर्वदामि ललिते तव पुण्यनाम, कामेश्वरीति कमलेति महेश्वरीति, श्रीशाम्भवीति जगताम् जननी परेति, वाग्देवतेति वचसा त्रिपुरेश्वरीति। साधुवादाः भवते। अयि सुरभारती समुपासकाः श्रोतारः, परिवर्तनशील जगति प्रतिदिनं प्रचल्यमाणां वार्तां प्रति अद्यतनीय भावः अद्यत्वे समाजे अत्यपेक्षितो वर्तते। देशविदेशयोः वार्ताः आदाय प्रस्तुता अस्ति कार्यक्रमस्य सहभागिनी द्रुतवाहिनी सुषमा कुमारी। केन्द्रेण विपणन सत्र आगामी पर आगामी सत्राय च कृते रबी सस्यानां न्यूनतम समर्थन मूल्ये वृद्धिः कृता। वाराणस्यां पंडित दीनदयाल उपाध्याय मल्टी ट्रैकिंग इति नामधेया परियोजना अपि अभिसंस्तुता। मन्त्रिमण्डलेन केन्द्र प्राशासनिक कर्मचारिभ्यः महार्घता अनुदाने 3% वृद्धिः अभिस्वीकृता। भारतीय जनता पार्टी दलीय नेता नायब सिंहः हरियाणायाः मुख्यमन्त्रिपदाय शपथम् अङ्गीकृतवान्। विदेशमन्त्रिणा एस जयशंकरेणोक्तं यत् भारतदेशेन इस्लामाबादे
SCO इति विचारविमर्शमञ्चेन सकारात्मक रचनात्मक कार्यच्च योगदानं प्रदत्तम्। नाइजीरिया देशे ईन्धनभण्डारणविस्फोटे 94 जनाः मृताः, 50 च आहताः सूच्यन्ते। भारत न्यूजीलैंड देशयोर्मध्ये बेंगलुरु क्रीडाङ्गणे प्रथम क्रिकेट अभ्यासस्य प्रथम दिवसस्य प्रतिस्पर्धा वर्षाकारणात् स्थगिता जाता। श्रोतारः भवतां ज्ञानसंवर्धने अस्मिन् ज्ञानविज्ञान प्रभागे उपस्थितो वर्तते गोस्वामी गिरधारीलाल प्राच्यविद्या प्रतिष्ठानस्य निर्देशकः डॉक्टर जीतराम भट्ट महोदयः। तेन सह संवादं करोति अस्माकं सहयोगी युवराज भट्टराई। नमो नमः प्रिय श्रोतारः। अद्यतन संस्कृत साप्ताहिकीति कार्यक्रमे सम्भाषणार्थम् उपस्थितः विशिष्टः अतिथिरस्ति अनेक शास्त्रव्युत्पन्नः सर्वश्लाघ्यचरितः नैक संस्कृत संवर्धन कार्यक्रमाणां प्रवर्तकः समन्वयकः प्रखर प्रवक्ता दिल्ली संस्कृत अकादम्याः हिन्दी मैथिली भोजपुरी अकादमीनां च प्राक्तनः सचिवः गोस्वामी गिरिधारीलाल प्राच्यविद्या प्रतिष्ठानस्य वर्तमानः निदेशकः आचार्यः डॉक्टर जीतराम भट्ट महोदयः। मान्य महोदय, अत्र भवतः स्वागतीकरणाय अवसरं प्राप्य अयं युवराज भट्टराई आत्मानं परम धन्यं मनुते। संस्कृत साप्ताहिकी कार्यक्रमे हार्दम् अभिनन्दनमस्ति। नमो नमः युवराज भट्टराई महोदय। तत्र आकाशवाण्याः अस्मिन् कार्यक्रमे अहम् आगतवान्, मम सौभाग्यं वर्तते। अस्तु महोदय, कथ्यते यत् पुराकाले भारतं शैक्षिकदृशा ज्ञानविज्ञान धार्मिकदृशा दार्शनिकरीत्या च सर्वथा समृद्धम् अवर्तत। अतः सर्वादौ अहं ज्ञातुमिच्छामि यत् तदानीन्तन प्राचीन भारतीय शिक्षा पद्धतिः कीदृशी आसीत्। कृपया संक्षिप्य प्रतिपाद्यताम्। सत्यमेव युवराज भट्टराई महोदय, तत्र विश्वस्मिन् विश्वे केवलं भारतदेशः एव एतादृशः आसीत् यत्रत्या शिक्षा पद्धतिः समृद्धा आसीत्। एवम् अस्माकं शिक्षा पद्धतिः तत्र वैज्ञानिकी शिक्षा पद्धतिः आसीत्, यस्यां छात्रस्य सर्वाङ्गीणः विकासः भवति स्म। एवम् तत्र या पद्धतिः अस्माकम् आसीत् तस्याः नाम आसीत् गुरुकुल शिक्षा पद्धतिः। सत्यम्। गुरुकुल शिक्षा पद्धतिः तत्र यथा प्राचीना वर्तते तथैव नवीना आधुनिकी अपि वर्तते। एवम्। अस्यां पद्धतौ छात्रः तत्र गुरुकुले तत्र गुरोः समीपे गुरु सकाशात् सः तत्र शिक्षां प्राप्य यदा समाजे गच्छति एवं तदा समाजस्य कृते, राष्ट्रस्य कृते, परिवारस्य कृते, न केवलं स्वकीयस्य देशस्य कृते अपितु विश्वस्य कृते एकः योग्यः नागरिकः भवति स्म। सत्यम्। तस्मिन् सन्दर्भे बहवः तत्र उदाहरणाः सन्ति। यथा अस्माकं ये आराध्याः सन्ति, भगवान् श्रीरामचन्द्रः, भगवान् श्रीकृष्णः, तेषां तु तत्र आदर्शः तत्र विश्वस्मिन् विश्वे प्रसिद्धः अस्ति एव। एवं तेषां तत्र विकासः, शिक्षाः गुरुकुले एव तत्र भवति स्म। एवं तत्र सान्दीपनी आश्रमे भगवता श्रीकृष्णेन तत्र वसिष्ठस्य, तत्र विश्वामित्रस्य भवन्तः जानन्ति एव। सुदाम्नः कृष्णस्य च तत्र सख्यता अपि तत्र यथा गुरुकुलीया एव सा शिक्षा आसीत्। एवं तस्याः एव शिक्षायाः प्रभावः यत् तादृश्यं सख्यं तत्र निर्धनता धनड्यता इति द्वयोः मध्ये भेदः नासीत्। कोऽपि भेदः नासीत्। युगपदेव उपविश्य पठन्ति स्म इति भवन्तः अत्र वक्तुम्। अस्तु महोदय, आचार्यवर, अहम् अग्रेसरामि तावत्। संस्कृतसाहित्ये ज्ञानस्य महन् महत्त्वम् अस्ति प्रतिपादितं, भवद्भिः अत्र प्रोक्तमपि। परम् अहं ज्ञातुमिहे यत् कीदृशं किमर्थं च अस्ति ज्ञानस्य माहात्म्यम्, अथ च किं शिक्षा, विद्या, ज्ञानं चेत्यादयः ये शब्दाः संस्कृतवाङ्मये प्रयुक्ताः ते समानार्थकाः एव सन्ति उत पृथक् पृथक् अवधारणा अस्ति समेषाम्, तद्विषये किमपि प्रतिपाद्यताम्। नहीं, तत्र समानार्थी तु न सन्ति। यतः किमस्ति, अधुना जना तेषां प्रयोगः
समानार्थी शब्देषु कुर्वन्ति। एवं एवं। किन्तु ते यतः ते नहीं जानन्ति। किन्तु अस्माकं शिक्षापद्धतौ यादृग्व्यवस्था आसीत् तादृश्यां शिक्षाव्यवस्थायाम् अस्माकं किम् आसीत्, ज्ञानं तु ज्ञानम् आसीत्, विद्या तु विद्या आसीत्, तत्र शिक्षा तु शिक्षा आसीत्। तो शिक्षा तु किं भवति, तत्र शिक्षणं तु प्रशिक्षणं, तत्र किं भवति, तत्र कस्यापि कौशलस्यापि शिक्षणं भवति। एवं दक्षता सम्पादनाय तत्र शिक्षणं भवति। एवं तत्र ज्ञानं किम् अस्ति, अधुना भवन्तः एकम् उदाहरणम् अहं ददामि, यत् यथा अधुना तत्र ज्ञानाय तु जनाः अधुना प्रयोगं कुर्वन्ति गूगल गुरु। एवं। तो गूगल गुरु अपि तत्र ज्ञानं ददाति, नॉलेज इति नॉलेज वर्तते, ज्ञाति। तत्र गूगल गुरु तु सम्यक् ज्ञानं करोति, स तत्र तस्य तत्र विस्मरणमपि न भवति। एवं। तत्र अधुना आर्टिफिशियल् इंटेलिजेन्सी अपि तत्र प्रयुज्यते। तत्र ज्ञानं तु तेन माध्यमेन अपि भवति। विद्या खलु मुण्डकोपनिषदि उक्तं, विद्या खलु परा अपरा द्वे विद्ये वेदितव्ये। तु तर्हि विद्यायाः महत्त्वं केवलं संस्कृत शिक्षा पद्धतौ, संस्कृत शास्त्रेषु और तथा च संस्कृत ऋषिभिः एव प्रतिपादितम्। अस्माकं संस्कृत परम्परायाः माध्यमेन एव तत्र विद्यायाः अवज्ञानं अवबोधनं ज्ञातुं शक्यते। अस्तु, तर्हि एते शब्दाः पृथक् पृथक् एव अवधारणायुताः सन्ति। अस्तु महोदय, भट्ट महोदय, संस्कृतसाहित्यं तु वैदिककालादेव अनारतं प्रवहति, यतोहि प्रथमः कालः खलु वैदिककालः इति अस्माभिः मन्यते। अहं बोद्धुमिच्छामि यत् वैदिककालाद् अधुना यावत् शिक्षायाः ज्ञानस्य च या परम्परा विकसिताः सन्ति, कथं विकसिता उत परिवर्तिता सन्ति अधुना यावत्, अस्मिन् विषये किमस्ति भवतः अभिमतम्? किमस्ति अधुना तु तर्हि किमस्ति, भौतिकवादस्य तत्र पराकाष्ठा वर्तते। एवं। तत्र किम् आसीत्, वैदिककाले तु यथा भवद्भिः पूर्वमेव तत्र स्वकीये प्रश्ने तत्र स्पष्टं कृतं यत् ज्ञानं विद्या अथवा शिक्षा, तु पूर्वस्मिन् समये तत्र विद्याया अधिकं महत्त्वम् आसीत्। जनाः तत्र छात्राः वा विद्यायाः कृते प्रवृत्ताः भवन्ति स्म। एवं। तत्र तस्मिन् समये तत्र शिक्षा पद्धतौ विद्यायाः कृते जनेषु छात्रेषु च अधिका प्रवृत्ति आसीत्। तत्र श्रुतिमाध्यमेन स्मृतिमाध्यमेन सत्यं तत्र शिक्षायाः व्यवस्था आसीत्। अधुनापि ये जनाः तत्र इच्छन्ति एवं ते स्मृतिमाध्यमेन एव तत्र शिक्षां ग्रहीतुं तत् प्रवृत्ता भवन्ति। एवं। यतः स्मृतिमाध्यमेन श्रुतिमाध्यमेन एव या शिक्षा भवति, या विद्या भवति, सा एव तत्र चिरन्तनी भवति। एवं। तर्हि श्रुतिविद्या तु वैदिकी विद्या भवति, स्मृतिकालः मनूनाम् इत्यादीनां याज्ञवल्क्यादिऋषीणां याः स्मृतयः लभ्यन्ते। यथा अत्र उक्तं, यथा द्वयो एव तत्र यदि वयं साधारणीकृत्य तत्र वक्तुं पारयामः, यथा वयं तत्र जानीमः, ज्ञानं भारः क्रियां विना। एवं सत्यं। तर्हि किम् अस्ति, श्रुतिः ज्ञानं, एवं स्मृतिः क्रिया। अस्तु अस्तु, क्रियात्वेन अस्माभिः क्रियात्वेन तत्र श्रुति स्मृति तत्र द्वयो यदि चेत् तत्र अवबोधनं भवति, तर्हि छात्रः विद्यायाम् अथवा शिक्षायाम् अथवा ज्ञाने पारङ्गतः भवति। यथा अस्माकं अधुना शिक्षा पद्धतौ अपि अस्ति यत् छात्रस्य सर्वाङ्गीण विकासः आवश्यकः, छात्रे तत्र प्रवृत्तीनां विकासः आवश्यकता, चरित्रनिर्माणः आवश्यकः, यदि प्रयोगेण ज्ञानम् इति प्रयोगेण ज्ञानम्। अस्तु अस्तु महोदय, संस्कृतवाङ्मये नैके शिक्षाग्रन्थाः समुपलभ्यन्ते। साम्प्रतिके समये तेषां प्रासङ्गिकतायाः उपयोगितायाः च विषये किमपि उच्यताम्? किमस्ति युवराज भट्टराय महोदय, किमस्ति यत् अधुना वयम् अस्माकं मिथ्याभासः वर्तते, मिथ्या आभासः किं वर्तते, यत् एजुकेशन् इति शिक्षा इति वदन्ति आङ्ग्लभाषायां, यत् येऽपि सिद्धान्ताः तत्र शिक्षाशास्त्री कक्षासु अपि तत्र पाठयन्ति जनाः, यत् अवधारणा तत्र पाश्चात्यदेशेभ्यः आगतः। एवं तत्र पाठयन्ति। सत्यम्। किम् अस्ति, अस्माकं परम्परायां 16 ऋषयः
अभवन् येषां तत्र शिक्षाशास्त्राणि सन्ति एवं यथा याज्ञवल्क्यः वर्तते, वसिष्ठः वर्तते, तत्र पाणिनिः वर्तते, तत्र हारितः वर्तते, तत्र शङ्खः वर्तते, लिखितः वर्तते, तत्र शशिर शिक्षाग्रन्थः वर्तते, तु षोडशाधिक और तत्र शिक्षा कीदृशी भवेत्, तत्र न केवलं शिक्षा पद्धति पृथक् पृथक् विषयाः ये भवन्ति। यथा पाणिनि शिक्षायाम् उच्चारणस्य एव तत्र भवन्तः जानन्ति एव, उच्चारणस्य एव तत्र विशदेन तत्र चर्चा वर्तते। एवम् अस्ति, पाणिनीयं तु अस्ति। भवता सम्भाषणार्थं नैजः बहुमूल्यः समयः कल्पितः, एतदर्थं भवते भूयांशो धन्यवादाः। धन्यवादाः, नमो नमः सर्वेभ्यः श्रोतृभ्यः अपि धन्यवादाः। अहो रुचिकरः संवादः एषः, धन्यवादाः भवते। श्रोतारः, संस्कृतं प्रति जिज्ञासेभ्यः श्रोतृजनेभ्यः अधुना प्रस्तुतमिदं दिग्दर्शनम्। अनुभागोऽयं कथ्यते अस्माकं सहयोगिन्या निधि तिवारी इत्यनया। भारत सर्वकारस्य शिक्षामन्त्रालयस्य संस्कृत संवर्धन योजनायाम् आन्तरिक गुणवत्ता आश्वासन प्रकोष्ठ दर्शन विभागस्य च संयुक्त तत्त्वावधाने त्रिदिवसीय अखिल भारतीय संस्कृत सम्मेलनं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरे नवम्बर मासस्य 15 दिनाङ्कतः 17 दिनाङ्कं यावत् आयोज्यते। केन्द्रीय संस्कृत विश्वविद्यालय संस्कृत भारती सत्यवती महाविद्यालयानां संयुक्त तत्त्वावधाने आयोक्ष्यमाणं त्रिदिवसीय अन्ताराष्ट्रिय संस्कृत विदुषी सम्मेलनं नवम्बर मासस्य 15 दिनाङ्कतः 17 दिनाङ्कं यावत् दिल्ली विश्वविद्यालयस्य सत्यवती महाविद्यालये आयोजयिष्यते। अपि च डॉक्टर हरिसिंह गौर विश्वविद्यालयस्य संस्कृत विभागेन वैदिक वाङ्मये विज्ञानमिति विषयम् अवलम्ब्य त्रिदिवसीय अखिल भारतीय वैदिक संगोष्ठी आयोजयिष्यते। एषा संगोष्ठी नवम्बर मासस्य 12 दिनाङ्कात् 14 दिनाङ्कपर्यन्तं प्रचलिष्यति, यस्याम् अनेके विद्वांसः शोधार्थिनः च शोधपत्राणि प्रस्तोष्यन्ते। नमो नमः। अस्तु बालाः, समागतोऽस्ति भवतां प्रभागः, यस्मिन् जतिन शर्मा एकां कथां श्रावयति। अयि भो बालाः, अद्य वयं पिपासितः काकः इतीमां कथां शृणुमः। एकः काकः आसीत्। सः पिपासितः आसीत्। सः जलं पातुम् इच्छति स्म। सः सर्वत्र भ्रमणं कृतवान्, किन्तु जलं न दृष्टवान्। सः एकम् उद्यानं गतवान्। तत्र एकः घटः आसीत्। काकः घटं दृष्टवान्। घटे अल्पं जलमासीत्। काकः जलं पातुं चेष्टां कृतवान्, किन्तु तस्य मुखं जलं न स्पृशति स्म। काकः अत्र तत्र दृष्टवान्, तस्य बुद्धिः न स्फुरति स्म। सः तदा शिलाखण्डसमूहं दृष्टवान्। ततः एकैकं शिलाखण्डम् आनीतवान्। तथैव शिलाखण्डं घटे पातितवान्। ततः जलम् उपरि आगतम्। काकः जलं पीत्वा सानन्दं गतवान्। आशास्ति यत् इयं कथा भवद्भ्यः सर्वेभ्यः रुचिकरा भवेदिति। प्रियाः सहृदयाः श्रोतारः, बालवल्लरी प्रभागस्य अनन्तरम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति, यत्र अस्माकं सहयोगी दीपक सोलंकी श्रावयति हिंदी, संस्कृत, गुजराती, मराठी, बांग्ला, पंजाबी भाषासु कानिचन वाक्यानि। हिंदी, निरोगी कौन है? हितकर भोजन करने वाला, मात्रा में खाने वाला तथा ऋतु के अनुसार भोजन करने वाला। संस्कृत, को रुख, हितभुख, मितभुख, ऋतभुख। गुजराती, સ્વસ્થ કોણ છે? જે તંદુરસ્ત ખોરાક ખાય છે, માત્રામાં ખાય છે અને ઋતુ પ્રમાણે ખાય છે. મરાઠી, નિરોગી કોણ आहे? હિતકર ભોજન કરનારા, પ્રમાણમાં ખાનારા અને ઋતુ અનુસાર ખાનારા હોય. બાંગ્લા, નિરોગી કે જેની સ્વાસ્થ્યકર ખાবার ખાન, સঠিક પરિમાણ અનુયાયી ખાન તથા ऋतु अनुसार खान. पंजाबी, तंदुरुस्त कौन है? पौष्टिक खाना खाने वाला, लोड़ मुताबिक खाना खाने वाला, या ऋतु अनुसार खाना खाने वाला. नूनमेव रुचिकरः स्यात् अयं संगमः.
अयि श्रोतृवृन्दाः अधुना तु कालः समायातः प्रस्थानवेलायाः। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवमेकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। तावत्पर्यन्तं भवन्तः सर्वे स्वीयजिज्ञासां प्रतिपुष्टिप्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।